श्रीमद् वाल्मीकि रामायणं सुंदरकांडं नवमः सर्गः। रावण भवने सीताम् अन्वेषयन् हनुमान्स्तत्र स्थित पुष्पक विमानम् आरुह्य अनेकावस्थापन्न प्रसुप्त नारीगणान् विलोकयति। तस्यालयवरिष्ठस्य मध्ये विमलमायतम् ददर्श भवनश्रेष्ठं हनुमान् मारुतात्मजः। अर्धयोजन विस्तीर्णमायतं योजनं महत् भवनं राक्षसेन्द्रस्य बहुप्रासादसङ्कुलं। मार्गमानस्तु वैदेहीं सीतामायत आयतलोचनाम्। सर्वतः परिचक्राम हनुमानरिसूदनः उत्तमं राक्षसावासं हनुमानवलोकयन् आससादात लक्ष्मीवान् राक्षसेन्द्र निवेशनं। चतुर्विषणैर्द्विरतैस्त्रिविषाणैस्तथैव च परिक्षिप्तमसम्भावम् असम्भादं रक्ष्यमाणमुदायुधैः राक्षसीभिश्च पत्नीभिः रावणस्य निवेशनम्। आहृताभिश्च विक्रम्य राजकन्याभिरावृतम् तन्न क्रमकराकीर्णं तिमिङ्गिलजशाकुलं वायुवेगसमादूतं पन्नगैरिवसागरं। याहि वैश्रवणे लक्ष्मीर्या चन्द्रे हरिवाहने या रावणगृहे रम्या नित्यमेवानपायिनी। याच राज्ञः कुबेरस्य यमस्य वरुणस्य च तादृशी तद्विशिष्टा वा रुद्धि रक्षो गृहेष्विह। तस्य हर्म्यस्य मध्यस्थ वेश्म चाभ्य सुनिर्मितं बहुनिर्यूह संयुक्तं ददर्श पवनात्मजः। ब्रह्मणोर्थे कृतं दिव्यं दिवीय विश्वकर्मणां विमानं पुष्पकं नाम सर्वरत्नविभूषितं। परेण तपसा लेभे यत्कुबेरपितामहात् कुबेरत्मोजसा जित्वा लेभे तद्राक्षसेश्वरः। ईहा मृगसमायुक्तैः कार्तस्वरहिरण्मयैः सुकृतैराचितं स्तम्भैः प्रदीप्तमिव च श्रिया। मेरुमन्दर सङ्काशैर्लिखद्भिरिवाम्बरं कूटागारैषुषाभगारैः सर्वतः समलङ्कृतं। ज्वलनार्क प्रतीकाशैः सुकृतं विश्वकर्मणां हेमसोपानयुक्तं च चारुप्रवरवेदिकं। जालवातायनैर्युक्तं काञ्चनैः पटिकैरपि दन्द्रनील महानील मणिप्रवर वेदिकं। विद्रुमेण विचित्रेण मणिभिश्च महाधनैः निस्तुलाभिश्च मुक्ताभिस्तलेनाभिविराजितं। चन्दनेन च रक्तेन तपनीयनिभेन च सुपुण्यगन्धिना युक्तम् आदित्यतरुणोपमम्। कूटागारैर्विराकारै विविधैः समलङ्कृतं विमानं पुष्पकं दिव्यं मारुरोह महाकपिः। तत्रस्थः सर्वतो गन्धं पानभक्ष्यान्न सम्भवं दिव्यं सुमूर्च्छितं जिघ्रन् रूपवन्तमिवानिलं। सगन्धस्थं महासत्त्वं बन्धुर्बन्धुमिवोत्तरम् इवोत्तमम् इतम एहीत्युवाचेव तत्र यत्र स रावणः। ततस्तां प्रस्थितशालां ददर्श महतीं शिवां रावणस्य महाकान्तां कान्तामिव वरस्त्रियं मणिसोपानविकृतां तेजसालविराजितां हेमजालविराजितां मणिसोपानविकृतां हेमजालविराजितां स्फटिकैरावृततलां दन्तान्तरित रूपिकां मुक्ता वज्रप्रवालैश्च रूप्यचामीकरैरपि विभूषिता मणिस्तम्भैः सुभहस्तं
बभूषिताम समय रुजिभिर अस्त्युच्छैः समन्तात्मवि समन्तात्सु विभूषितैः तदम्बै पक्षैरिवात्युच्छैर् दिवं संप्रस्थितामिव महत्या कृतया स्तीर्णां पृथिवीलक्षणाङ्कया पृथिवीमिव विस्तीर्णां सराष्ट्रगृह शालिनीं नादितां मत्तवै वै मत्तविहग्गैर् दिव्यगन्धादिवासितां पराध्यास्तरन् तरणोपेतां रक्षोदिपनिषेवितां धूम्रगुरुधूपेन विमलां हंसपाण्डुरां पत्रपुष्पोपहारेण कल्माषीमिव सुप्रभां मनसो मोदजननीं वर्णस्यापि प्रसादिनीं तां शोकनाशिनीं दिव्यां श्रियसञ्जननीमिव इन्द्रियाणीन्द्रियार्थैस्तु पञ्च पञ्चाभिरुत्तमैः तर्पयामासमातेव तदा रावणपालिता स्वर्गोऽयं देवलोकोऽयम् इन्द्रस्यापि पुरी भवेत् सिद्धिर्भवेयं परा हि स्यादित्यं मन्यत मारुतिः प्रद्यायतम् इवापश्यत् प्रदीपास्तत्र काञ्चनां दूर्तानिव महादूतै देवनेन पराजितान् दीपानां च प्रकोषेण तेजसा रावणस्य च अर्चिर्भिर्भूषणानां च प्रदीप्त यभ्यमन्यत ततो पश्यत् कुतासीनं नानावर्णाम्बरस् स्रजं सहस्रं वरनारीणां नानावेशविभूषितं परिवृतेर्धरात्रे तु पाननिद्रावशङ्गतम् क्रीडित्वो परतं रात्रौ प्रसुप्तं बलवत्तता तत्प्रसुप्तं विरुरुचे निःशब्दान्तरभूषितं निःशब्दहंसभ्रमरं यथा पद्मवनं महत् तासां संभृतधान्यानि मीलिताक्षीणि मारुतिः अपश्यत् पद्मगन्धीनि वदनानि सुयोषितां प्रबुद्धानीव पद्मानि तासां भूत्वा क्षपाक्षये पुनः संवृतपत्राणि रात्राविव वसुस्तदा बभुस्तदा पुनः संवृतपत्राणि रात्राविव बभुस्तदा इमानि मुखपद्मानि इमानि मुखपद्मानि नियतं मत्त षट्पदाः अम्बुजानीव फुल्लानि प्रार्थयन्ति प्रार्थयन्ति पुनः पुनः इति वा मन्यत श्रीमान् उपपच्या महाकपिः मेनेः गुणतस्तानि समानि सलिलोद्भवैः सा तस्य शुशुभे शाला ताभिस्त्रीभिर्विराजिता शरदीव प्रसन्नाद्योस्ताराभिरविशोभिता ताराभिरभिशोभिता स च ताभिः परिवृत शुशोभे राक्षसाधिपः यथा ह्युडुपति श्रीमान् ताराभिरिव संवृतः याश्यवन्ते अम्बरा ताराः पुण्यशेषसमावृताः इमास्ता संगता कृत्स्ना इति मेने हरिस्तदा ताराणामिव सुव्यक्तं महतीनां शुभाषितं सुभाचिषां प्रभावर्णप्रसादाश्च विरेजुस्तत्र योषितां व्यावृत्तकच पीनस्त्र प्रकीर्णवर भूषणाः पानव्यायाम कालेषु निद्रोपहत चेतसः व्यावृत्त तिलका काशीद्दुद्भान्त नूपुराः पार्श्वे गलितहाराश काशीत् परमयोषितः मुक्ताहारवृताशान्याः काशीत् प्रस्रस्तवासतः व्याविद्धरशना दामा किशोर्ये
किशोर्य इव वाहिताः अकुण्डलधराशान्या विच्छिन्न मृदितस्तर स्रजः गजेन्द्र मृदिताः फुल्ला लता इव महावने चन्द्रांशुकिरणाभाष हारकासां चिदुद्गताः हंसा इव बभूसुप्ता स्तनमध्येषु योषिताम् अपरासां च वैदूर्याः कादम्बा इव पक्षिणः हेमसूत्राणि चान्यासां चक्रवाका इवाबलम् इवाभवन् हंसकारण्डवो पेताश् चक्रवाकोपशोभिताः आपगा इव तारेजुर् जगनैः पुलिनैरिव किङ्किनी जालसङ्काशास्ता हेम विपुलाम्बुजाः भावग्रहा यशस्थिराः सुप्ता नद्य इव बभुः मृदुष्वङ्गेषु वासांचित् कुचाग्रेषु च संस्थिताः भूषणानीव शुभभूषणराजत राजयः अंशुकान्ताश्च वासाञ्चिन् मुखमारुतं कम्पिताः उपर्युपरि वक्त्राणां व्याधूयन्ते पुनः पुनः ताः पताका इवोद्धूताः पत्नीनां रुचिरप्रद्भाः नानावर्णसुवर्णानां वक्त्रमूलेषु रेजिरे ववल्गुश्चात्र वाकासाञ्चित् कुण्डलानि शुभांशिषां मुखमारुतं सङ्केम् असङ्कम्पैर्मन्दं मन्दं च योषितां शर्करा सवगन्धश्च सवगन्धः च सः प्रकृत्या सुरभिः सुखः तासां वदना निःश्वासः सिषेवे रावणं तदा रावणा न शङ्काश्च काशीद्रावणयोषितः मुखानि च सपत्नीनाम् उपाजिघ्नन् पुनः पुनः अत्यर्थं सक्तमनसो रावणे तावरा स्त्रियः अस्वतन्त्रात् सपत्नीनां प्रियमेवाचरंस्तदा बाहु उपनिधायान्ताः पारिहार्या विभूषिताः अंशुकानि च रम्याणि प्रमदास्तत्र शिशिरे अन्या वक्षसि चान्यस्यास्तस्याः काचित् पुनर्भुजम् अपरा त्वङ्कमन्यस्याश्चाप्यपरा कुचौ ऊरुपार्श्वकटीपृष्टम् अन्योन्यस्य समाश्रिताः परस्परनिविष्टाङ्ग्यो मदस्नेह वशानुगाः अन्योन्यस्याङ्ग संस्पर्शापि प्रियया सुमध्यमाः एकीकृतभुजाः सर्वा सुषुभुस्तत्र योषितः अन्योन्यभुजसूत्रेण स्त्रीमाला ग्रथिता हि सा मालेव ग्रथिता सूत्रेषु शुभे मत्त पट्पद मत्त षट्पदा लतानां माधवे मासि फुल्लानां वायुसेवता सेवनात् अन्योन्यमालग्रथितं संसक्तकुसुमोच्चयम् प्रतिवेष्टित सुस्कन्धमन्योन्य भ्रमराकुलम् आसीत् वनमिवोद् दूतं स्त्रीवनं रावणस्य तत् अचितेष्वपि सुव्यक्तम् अचितेष्वपि सुव्यक्तं न तासां योषितां तदा विवेकं शक्यमादातुं भूषणाङ्गाम्बरस्रजां रावणे सुखसंविष्टे ता स्त्रियो विविधप्रभाः ज्वलन्तः काञ्चनादीपा प्रेक्षन्तो निमिषा इव राजर्षी विप्रदैत्यानां गन्धर्वाणां च योषितः रक्षसां चाभवन् कन्यास्तस्य कामवशङ्गताः
युद्धकामेन ताः सर्वा रावणेन हृता स्त्रियः समदा मदनेनैव मोहिता काश्चिदागताः न तत्र काश्चित् प्रमदा प्रसह्य वीर्योषपन्नेन गुणेन लब्धाः न चान्यकामापि न चान्यपूर्वा विना वरार्ह जनकात्मजां तु न चाकुलीना न च हीनरूपा न दक्षिणानानुपचारयुक्ता भार्या भवत्तस्य न हीन सत्त्वा न चापि कान्तस्य न कामनीया बभूव बुद्धिस्तु हरीश्वरस्य यदीदृशी राघवधर्मपत्नी इमा महाराक्षसराजभार्याः सुजातमस्येति हि साधुबुद्धेः पुनश्च सोचिन्तय दातरूपो ध्रुवं विशिष्टा गुणतो हि सीता अतायमस्यां कृतवान् महात्मा लङ्केश्वर कष्टमनार्य कर्म इत्याशे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये सुन्दरकाण्डे नवमः सर्गः।